हाँ। ओम विश्वं विष्णुवषट्का विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूत्कृद्भुतभद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमां गतिः अव्यये पुरुषः साक्षी क्षेत्रज्ञ क्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवपुरुषोत्तम सर्वशिवस्थाणुर्भूतादिनिधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमयो ऋषिकेश पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्तष्टस्तविष्टोस्तविरो ध्रुवः अग्रहयः शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः प्रभुतस्त्रिगुप्तानः पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठं श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर शक्रतज्ञः कृतिरात्मवान् ईश्वरेशः शरणं शर्म विश्वरेतः प्रजाभवः अहं संवत्सरो व्यालप्रत्ययः सर्वदर्शनः सुरेशः आजः सर्वेश्वर सिद्धिः सिद्धिः सर्वादिरुच्यत प्रशाकपिरमेयात्मा सर्वयोग विनस्रुतः वसूर्व वसूरसुम्ना सत्यः समात्मा समितिः समः अमोघ पुनरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रभौषीरा बभ्रुर्विश्वर्योनिशुचिश्रवः अमृतः शाश्वतस्थाणुर्वर्रारोहो महातपः सर्वविद्भाणुर्विश्वक्षेणो जनार्दनः वेदो वेदविदं वेद वेदो वेदविदङ्गो वेदविदङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यभुश्चतुर्द्रष्टौ चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुरजगदादिजः अणोघविजोजेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्राशुरमोघः शुचिरुर्जितः अतीन्द्रियः सङ्ग्रहो सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो मोहत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अन्यदेशो वपुर्श्रीमान् अमेयात्मा महाद्रिधः महेश्वासो महीभरता श्रीनिवासा सताङ्गतिः अनिरुद्धस्रानन्दो गोविन्दो गोविन्दाम्पतिः मरीचिधर्मणो हंसः सुपर्णो भुजगौतमः हिरण्यनाभसूतपः पद्मनाभ प्रजापतिः अमृत्युः सर्वद्रक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मशनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्त्रग्विवाचस्पतिरुदारधिः अग्राणिर्ग्रामाणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् अवर्तन निवृत्तात्मा संवृतः संप्रमर्दनः अहं समतर्को वह्निरनिलोधरनिधरः सुप्रसाद सुप्रसाद प्रसन्नात्मा विश्वदृग् विश्वभुग् विभुः सत्कर्ता सत्कसाधुर्जन्नुरनारायणो नरः असंख्यो प्रमेयात्मा विशिष्टशिष्टकृच्छिचिः सिद्धार्थ सिद्धिसङ्कल्पः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वषप्रवा वशोधरः वर्धनो वर्धमानश्च स्विवक्तः श्रुतिसागरः सुभुजो धुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूप बृहद्रूप शिपिविष्टप्रकाशनः
ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधे जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृतगावार्तो नैकमायो महाशनः अद्रश्यव्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्यष्टः शिखण्डी नहुषो वृषः क्रोधः कृत्कर्ता विश्वर्बाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः आपानिधिरधिष्ठाम अप्रमतः प्रतिष्ठितः स्कन्दः स्कन्दधुरो धूर्यो वरदो वायुवाहनः वासुदेव बृद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिजनेश्वरः अनुकलश्चताव्रतः पद्मिनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महादिरुद्धवृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीम समायज्ञो हविर्हरिः सर्वलक्षण्यो लक्ष्मीमान् समन्तिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताक्षणः उद्भवः क्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः पराधिः परमस्पष्टस्तुष्टपुष्टक्षुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणदः प्रणवः पृथुः हिरण्यगर्भो शत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुसुदर्शनकालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्राम विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजम् अव्ययम् अर्थो महाकोशो महाभोगो महाधनः अन्निर्विन्नस्तविष्टो भूर्धर्मयुपो महामकः नक्षत्रनेमि नक्षत्रिक्षमक्षाम समीहनः यज्ञयज्ञो मह्युजश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शिर्विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमखः सुक्षमः सुघोष सुखदः सुरत मनोहरो जितक्रोध वीरबाहुर्विदारणः स्वापनः स्वविशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सि रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसत्तक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भुरिदक्षिणः सोमपः मृतः सोमः पुरुजित्पुरुषोत्तमः विनयो जय सत्यसन्धो दाशरः सात्वतां पतिः जीवो विनेता साक्षी मुकुन्दोऽमितविक्रमः अम्बो निधिरनन्तात्मा मोहोद्धिशयोऽन्तकः अजो महर्ह स्वभाव्यो जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्याक्षो महाशङ्क कृतान्त्कृता महावराहु गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गविरो गहनो गुप्तश्चक्र गदाधरः वेदो वेदास्वाङ्गजितो कृष्णो दृढः सङ्कर्षणोचितः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगहानन्दे वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुरगति सप्तमः सुधन्वा खण्डपरशुरदारुणो द्रविणप्रदः
दिविस्पृक् सर्वद्रग्व्यासो वाचस्पतिरयोनिजः त्रिसामासामगसाम निर्वाणं भेषजभिषक् सन्न्यासकठमोशान्तो निष्ठाशान्तिपरायणम् शुभांगः शान्तितस्रष्टा कुमदः कुलेशयः कोयितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अन्निवर्तिनिवृत्तात्मा संक्षिप्ता श्रीमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमता श्रीमन्तावरः श्रीधः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमाल्लोकत्रयाश्रयः स्वाक्षस्वाङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सतकीर्तिश्चन्न संशयः उदीर्ण सर्वतोचक्षुस् अनिशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष् अर्चिष्मानर्चित् कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नोमिति विक्रमः कालनेमिनिहावीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिया हरिः कामदेवः कामपालः कामिकान्तः कृतागमः अणुदिशो वपुर्विष्णुर्वीरनन्तो धनञ्जयः ब्रह्मणो ब्रह्मकद्ब्रह्मा ब्रह्मा ब्रह्मा विवर्धनः ब्रह्मविद् ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मणप्रियः महाकर्मो महाकर्मा महातेज महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्र स्तुतिस्तोतारणप्रियः पूर्णः पुरैता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीतकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुरसुम्ना हविः सद्गतिः सत्कृतिः सत्ता सदभृतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासा सुयामुनः भूतावासु वासुदेव सर्वासो निलयो नलः दर्पः दर्पतो दृप्तो दुर्दुरोतापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिर्मान् अनेकमूर्तिर्व्यक्तश्चतमूर्तिश्चताननः एकोनैकसवककी यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चन्दनांगदी वीरः विषमशून्यो धृताशीरश्चलश्चलः अमानिमानुदो मन्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधुजो धन्य सत्यमेधा धराधरः तेजो वृक्षो द्युतिधरः सर्वशस्त्रमृतांवरः अग्रहो निग्रहो व्यग्रो नैकशङ्को गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरो सुन्दो रत्ननाभः सुलोचनः अर्कुवाज संगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृतं स्मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः स्मृतः सिद्धिः शत्रुजि शत्रुतापनः न्योग्रदोदुम्बर शश्वतश्चाणुरान्ध्रनिषूदनः सहस्राचि सप्तजिह्वः सप्तेदा सप्तवाहनः अमूर्तिर्नवोचिन्तो भयकृद्भयनाशनः अन्नुर्भतकृशस्थूलो गुण्भ्रन्निर्गुणो महान् अधृतस्वदतः स्वास्य प्राङ्वंशवंशवर्धनः भारभूत्कथितो योगीश सर्वकामदा अश्रमश्रमणश्याम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसो नियन्ता नियमो यमः सत्त्ववान् सात्विकी सत्यः सत्यधर्मपरायणः
अभिप्राय प्रियारोह प्रियकृत्रितिवर्धनः विहाय सगतिर्ज्योतिस् सुरुचिर्हुद्भुगु भुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनंत उद्भुक्भोक्ता सुखदो नैकजोऽग्रजः अन्निर्विण्ण सदामर्षिर्लोकाधिष्ठानमद्भुतः अनन् सनातनतमः कपिलः कपिरप्ययः स्वास्ति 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 कृत् स्वास्ति भुक् स्वास्ति दक्षिणः अरो अरौद्रः कुण्डलीचक्रे विक्रमर्जितशासनः शब्दतिगः शब्दसः शिशिरे शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणाक्षमिनौ वरः विद्वतमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारुणदुष्कृतिः पुण्यदुःस्वप्ननाशनः वीरः वरक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनाधिर्भूर्भो लक्ष्मीर् सुवीरो रुचिराङ्गन्दः जननो जन्मादिर्भीमो भीमपराक्रमः अधारनिलयो धाता पुष्पहास प्रजागरः ऊर्ध्वर्गसत्पदाचार प्राणद प्रणवः पनः प्रमाणं प्राणनिलया प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वः सविता प्रपितामहः यज्ञयज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद् यज्ञकृद् यज्ञि यज्ञभुग् यज्ञसाधनः यज्ञान्तं कृतज्ञ गुह्य अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दन स्रष्टा सप्पापनाशनः शङ्खं भ्रनन्दकी चक्री शारङ्ग धन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खं भ्रनन्दकी चक्री शारङ्ग धन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुध सर्वप्रहरणायुध ओम नमो इति जय श्री कृष्ण।